ॐ श्री परमात्मने नमः। ॐ श्री परमात्मने नमः। अथ पञ्चदशोऽध्यायः। अथ पञ्चदशोऽध्यायः। श्रीभगवानुवाच। श्रीभगवानुवाच। ऊर्ध्वमूलमधः शाखम्। ऊर्ध्वमूलमधः शाखम्। अश्वत्थं प्राहुरव्ययम्। अश्वत्थं प्राहुरव्ययम्। छन्दांसि यस्य पर्णानि। छन्दांसि यस्य पर्णानि। यस्तं वेद स वेदवित्। यस्तं वेद स वेदवित्। अधश्चोर्ध्वं प्रसृतास्तस्य शाखाः। अधश्चोर्ध्वं प्रसृतास्तस्य शाखाः। गुणप्रवृद्धा विषयप्रवालाः। गुणप्रवृद्धा विषयप्रवालाः। अधश्च मूलान्यनुसन्ततानि। अधश्च मूलान्यनुसन्ततानि। कर्मानुबन्धीनि मनुष्यलोके। कर्मानुबन्धीनि मनुष्यलोके। न रूपमस्येह तथोपलभ्यते। न रूपमस्येह तथोपलभ्यते। नान्तो न चादिर्न च सम्प्रतिष्ठा। नान्तो न चादिर्न च सम्प्रतिष्ठा। अश्वत्थमेनं सुविरूढमूलम्। अश्वत्थमेनं सुविरूढमूलम्। असङ्गशस्त्रेण दृढेन छित्त्वा। असङ्गशस्त्रेण दृढेन छित्त्वा। ततः पदं तत्परिमार्गितव्यम्। ततः पदं तत्परिमार्गितव्यम्। यस्मिन् गता न निवर्तन्ति भूयः। यस्मिन् गता न निवर्तन्ति भूयः। तमेव चाद्यं पुरुषं प्रपद्ये। तमेव चाद्यं पुरुषं प्रपद्ये। यतः प्रवृत्तिः प्रसृता पुराणी। यतः प्रवृत्तिः प्रसृता पुराणी। निर्माणमोहाजितसङ्गदोषाः। निर्माणमोहाजितसङ्गदोषाः। अध्यात्मनित्या विनिवृत्तकामाः। अध्यात्मनित्या विनिवृत्तकामाः। द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैः। द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैः। गच्छन्त्यमूढाः पदमव्ययं तत्। गच्छन्त्यमूढाः पदमव्ययं तत्। न तद्भासयते सूर्यः। न तद्भासयते सूर्यः। न शशाङ्को न पावकः। न शशाङ्को न पावकः। यद्गत्वा न निवर्तन्ते। यद्गत्वा न निवर्तन्ते। तद्धाम परमं मम। तद्धाम परमं मम। ममैवांशो जीवलोके। ममैवांशो जीवलोके। जीवभूतः सनातनः। जीवभूतः सनातनः। मनःषष्ठानीन्द्रियाणि। मनःषष्ठानीन्द्रियाणि। प्रकृतिस्थानि कर्षति। प्रकृतिस्थानि कर्षति। शरीरं यदवाप्नोति। शरीरं यदवाप्नोति। यच्चाप्युत्क्रामतीश्वरः। यच्चाप्युत्क्रामतीश्वरः। गृहीत्वैतानि संयाति। गृहीत्वैतानि संयाति। वायुर्गन्धानि वाशयात्। वायुर्गन्धानि वाशयात्। श्रोत्रं चक्षुस्पर्शनं च। श्रोत्रं चक्षुस्पर्शनं च। रसनं घ्राणमेव च। रसनं घ्राणमेव च। अधिष्ठाय मनश्चायम्। अधिष्ठाय मनश्चायम्। विषयानुपसेवते। विषयानुपसेवते। उत्क्रामन्तं स्थितं वापि। उत्क्रामन्तं स्थितं वापि। भुञ्जानं वा गुणान्वितं। भुञ्जानं वा गुणान्वितं। विमूढानानुपश्यन्ति। विमूढानानुपश्यन्ति। पश्यन्ति ज्ञानचक्षुषः। पश्यन्ति ज्ञानचक्षुषः। यतन्तो योगिनश्चैनं। यतन्तो योगिनश्चैनं। पश्यन्त्यात्मन्यवस्थितं। पश्यन्त्यात्मन्यवस्थितं। यतन्तोऽप्यकृतात्मानः। यतन्तोऽप्यकृतात्मानः। नैनं पश्यन्त्यचेतसः। नैनं पश्यन्त्यचेतसः। यदादित्यगतं तेजः। यदादित्यगतं तेजः। जगद्भासयतेऽखिलम्। जगद्भासयतेऽखिलम्। यच्चन्द्रमसि यच्चाग्नौ। यच्चन्द्रमसि यच्चाग्नौ। तत्तेजो विद्धि मामकम्। तत्तेजो विद्धि मामकम्। गामाविश्य च भूतानि। गामाविश्य च भूतानि। धारयाम्यहमोजसा। धारयाम्यहमोजसा। पुष्णामि चौषधीः सर्वाः। पुष्णामि चौषधीः सर्वाः। सोमो भूत्वा रसात्मकः। सोमो भूत्वा रसात्मकः। अहं वैश्वानरो भूत्वा। अहं वैश्वानरो भूत्वा। प्राणिनां देहमाश्रितः।